नमो नमः। अधुना श्रीमद्भगवद्गीतायाः सप्तदश अध्यायस्य एकविंशति श्लोकः व्याख्यायते। पूर्वमेव सात्विकदानस्य विषये कथितमासीत्, यत्र कर्तव्यम् इति ज्ञात्वा उपकारं येन केनचित् न कृतम् अर्थात् अनुपकारिणे जनाय देशकालपात्रादि विचारं विना निस्वार्थभावनया दीयते तत् सात्विकम् इति आलोचितम्। दातव्यं इति यद्दानं दीयते अनुपकारिणे, दानं दातव्यं, दानम् अस्माकं दानप्रदानम् अस्माकं कर्तव्यम् इति ज्ञात्वा बुद्ध्वा यदा कस्मै अपि जनाय योग्याय जनाय येन कदापि अस्माकं कृते उपकारः न कृतः यदि एवं भूताय जनाय दानं दीयते देशकालपात्रादीनां विचारं विना, स्थानस्य कालस्य पात्रस्य त्रयाणां विचारं विना यदा निस्वार्थभावनया कस्मैचित् दानं दीयते, दानं दातव्यं योग्याय मानवाय योग्याय व्यक्ते दातव्यम् एवं विचिन्त्य दीयते तदा तत् सात्विकम् इति कथितमासीत्। अद्य राजसदानं विषये, राजस्य दानं कीदृशं तस्य विषये, राजस्य दानस्य विषये किञ्चित् आलोकपातः क्रियते, विचारः क्रियते। यत् तु प्रत्युपकारार्थं यद्दानं उपकारं मनसि कृत्वा फलम् उद्दिश्य वा पुनः अथवा मनसि एवं दानात् परं एवं फलं तस्मात् प्राप्स्यते, अहं यस्मै दानं ददामि सः अपि किमपि मह्यं पश्चात् प्रदास्यति तस्मात् मम एतादृशं फलं प्राप्स्यते। गिव् अण्ड् टेक्, यदि एवं कश्चित् चिन्तयति मया दानं दत्तं सः अपि मह्यं दास्यति तदा एतद्दानं राजसं कथ्यते। राजसं दानम् इच्छां विना दीयते, परिक्लिष्टं परिक्लिष्टं यत्र क्लेशः वर्तते न दास्यामि, दानं यत्र स्वच्छया न दीयते, पश्चात्तापे न दीयते, अनिच्छापूर्वकं दीयते, इच्छा नास्ति परन्तु तत्र कार्यं प्रापणीयं, स मम सहायतां करिष्यति एवमेव विचिन्त्य यत्र दानं दीयते तद्दानं राजसं कथ्यते। यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतं। यत्तु प्रत्युपकारार्थं यद्दानं प्रति उपकारं प्राप्तुम्, उपकारस्य विनिमयेन उपकारः यत्र एव असाक्रियते, यत्र उपकारस्य प्रत्युपकारस्य फलम् इच्छा दातुः मनसि भवति, यद्यपि स एतादृशं दानं दातुं न इच्छति परन्तु फलं प्राप्स्यति, फलं भविष्यति प्राप्स्यति, सः मम सहायतां करिष्यति, एतादृशी स्वार्थपर स्वार्थीभावना यत्र वर्तते तत् दानं
राजसम इति विख्यातम अस्ति। यत्तु प्रत्युपकारार्थम फलं उद्दिश्य वा पुनः दियते च परिक्लिष्टं तद्दानं राजसंस्मृतम्। पुनश्च किं नाम तामसं दानं, तामसदानं कीदृशमस्ति जिज्ञासायां पुनः भगवता श्रीकृष्णेन स्पष्टं कृतम्। अदेशकलत् यद्दानम् अपात्रेभ्यश्च दीयते असकृत् अवज्ञातं तत् तामसं तदुदाहृतम्। अदेशकल यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतम् अवज्ञातं तत् तामसम् उदाहृतम्। अत्र तामसदानस्य विषये कथितम् अस्ति। अदेशकाले न देशः अदेशः यद्दानम् अपवित्रस्थाने दीयते अनुचिते स्थाने दीयते य न देशः न उचितं स्थानम्। यद्दानम् अकाले यः कालः उचितः नास्ति अनुचितः कालः अस्ति। अपात्रेभ्यः यः दानं ग्रहीष्यति सः न तु योग्यपात्रः अयोग्यः अस्ति। असकृत् असत् कृत् असत्कृतम् असत्कृतं विना सम्मानम् असत्कृतं न सत्कृतम् असत्कृतम् अवज्ञातम् अवज्ञातं विना ध्यानेन विना चिन्तनेन विना पूर्वयोजनया विना सम्मानेन दीयते तत् तामसं तद्दानं तामसं कथ्यते उदाहृतं कथितम्। अर्थात् तामसं दानं यदा दीयते तदा स्थानस्य पवित्रतायाः विषये चिन्तनं न क्रियते, समयस्य पवित्रतायाः विषये चिन्तनं न क्रियते, योग्यव्यक्तेः व्यक्तेः योग्यताविषये चिन्तनं न क्रियते। एवं विना चिन्तनं तस्मै तद्दानं विना विचारेण दीयते, विना विचारेण विना ध्यानेन विना पूर्वविचारेण दीयते तदा एतत् दानं तामसमिति कथ्यते। अदेशकलयद्दानम् अपात्रेभ्यश्च दीयते असत्कृत् असत्कृतमवज्ञातं तत् तत्तामसमुदाहृतम्। अत्र तामसदाने यदा दानं दीयते यः दानं गृह्णाति स न तु योग्यः भवति, स अयोग्यः भवति, तस्य योग्यतायाः विषये दाता सम्यक्तया चिन्तनं न करोति। तस्य कृतस्य विषये यः दानं गृह्णाति तस्य कीदृशं कृतम् अस्ति, तस्य कीदृशम् उत्तमं कृतम् अस्ति वा न, स उत्तमं कार्यं करोति वा न, तस्य चरित्रं कीदृशम् अस्ति, तस्य व्यवहारः कीदृशम् अस्ति, तस्य समीपे स शिष्टाचारं मानयति वा न, स शिष्टा
अथवा अशिष्टः एवं न चिन्तनं क्रियते बिना चिन्तनं बिना पूर्वविचारं स्थानस्य उचितं विचारं विना कालस्य उचितं विचारं विना कुस्थाने कुपात्रे कुस्थाने कुकाले कुपात्रे कुविचारेण अथवा बिना विचारेण दीयते यदा तद्दानं तामसदानं कथ्यते। पुनः अदेशकालयद्दानमपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत् तामसमुदाहृतं तत्तामसमुदाहृतं नमो नमः।